अत्यधिष्ठन्तयाङ्गुणो पुरुषये वेदगुं सर्वो यद्धूतयज्ञभव्यो उदामृतत्वस्य शाणः यदन्नेनातिरोहति एतावानस्य महिमा अथ च यागुश्च पुरुषः पादोऽस्य विश्वभूतः त्रिपादोर्ध्व उदयत्पुरुषः पादोऽस्येह भवात् पुनः विसंव्यक्रामतो सायणानजने अभि तस्मात् विराडजायत विराज अभिपुरुषः सजातो अत्यरिच्यत पश्चात् भूमिमथ पुरः वीराज्यो ग्रीष्म इत्म शरद्भविः सप्तास्य संवरिधयः त्रिसप्तसमिधः कृताः देवायज्ञं दन्मानाः अबद्धं पुरुषो मयो तैयज्ञं बर्हिषि प्रोक्षन् पुरुषं जातमग्रतः तेन देवा अयजन्त साध्यारुषयच्चये तस्मात् सर्वहुतः समृतं मृषदास्यो तयो गुस्तागच्छक्रे वायव्यान् आरण्यान् ग्राम्याच्चये तस्मात् यज्ञानि धर्माणि प्रथमान्यासन् ते हरागं महिमानः सजन्त यत्र पूर्वे साध्याः सन्ति देवाः अभ्यः सम्भूतः पृथिव्यैरथाश्च अविद्यात् तस्य देवा धनवशे हरिश्च लक्ष्मी सपत्न्यो अहोरात्रे पार्श्वे नक्षत्राणि रूपौ अश्विनौ व्यात्तौ इष्टं मनिषाण अमुं मनिषाण सर्वं मनिषाण ॐ तच्छय्यारावृणीमहे नादं यज्ञाय सञ्जतुष्पद ॐ शान्तिः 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 ॐ ब्रह्मणे ब्राह्मणमालभते क्षत्राय राजन्यो मरुभ्यो वैश्यो तमसे शूद्रौ तमसे तस्करौ नारकाय वीराणौ ओम हनुमते नमः। ओम मारुतात्मजाय नमः। ओम तत्त्वज्ञानप्रदाय नमः। ओम सीतादेवी मुद्रप्रदायकाय नमः। ओम अशोकावनिकाक्षेत्रे नमः। ओम सर्वमायाविभञ्जनाय नमः। ओम सर्वबन्धविमोक्त्रे नमः। ओम रक्षो विध्वंसकारकाय नमः। ओम परविद्यापरिहाराय नमः। ओम परसूर्यविनाशनाय नमः। ओम परमन्त्रनिराकर्त्रे नमः। ओम परचन्द्रप्रभेदकाय नमः। ओम सर्वग्रहविनाशिने नमः। ओम भीमसेन सहायकृते नमः। ओम सर्वदुःखहराय नमः। ओम सर्वलोक